सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्।
सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे
मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः
त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्।
सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे
मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्। शङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः
त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्तीं जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत् सशङ्खचक्रं गदापद्मं धारयन्ति जनार्दनः त्राता विष्णुहरिः तन्मे मङ्गलं सर्वदा भवेत्